మునిత్రయ ప్రార్థన. ఏనాక్షరసమామ్నాయమధిగమ్య మహేశ్వర కృత్స్నం వ్యాకరణం ప్రోక్తం తస్మై పాణినయే నమః. ఏన ధౌతా గిరఃపుంసాం విమలైః శబ్దవారిభిః తమశ్చాజ్ఞానజం భిన్నం తస్మై పాణినయే నమః. వాక్యకారం వరరుచిం భాష్యకారం పతంజలిం పాణినిం సూత్రకారం చ ప్రణతోస్మి మునిత్రయం. ఓం నమః పాణిని కాత్యాయన పతంజలిభ్యః శబ్దవిద్యా సంప్రదాయ ప్రవర్తకేభ్యో మునిభ్యో మహద్భ్యో గురుభ్యः. अस्यां कक्षायामपि तद्धितप्रकरणे कालवाचकप्रातिपदिकेभ्यः तद्धितप्रत्ययाः समापिताः गतकक्षायाम्. इदानीं नूतनं सूत्रं स्वीक्रियते. त्रयः पञ्चाशत्तमसूत्रं 4353. तत्र भवः. तत्र भवः इति तथितप्रकरणे उपाधिकारसूत्रम्. अधिकारसूत्रं तु ञाप् प्रातिपदिकात् अनन्तरं तद्धिताः च इति. तत्र भवः. अत्र तत्र इति सप्तमी समर्था विभक्ति. सप्तमी समर्थादेव प्रातिपदिकात् प्रत्यय विधानं भवति. कस्मिन् अर्थे भवति? भवः इत्यर्थे. भवः इत्युक्ते भूधातोः सप्तार्थे भूधातोः भवः इति रूपं. भवः मीन्स् एक्सिस्टेन्स्. यद्यपि भव इति शब्दस्य जन्म इत्यपि अर्थो भवति, अस्मिन् सूत्रे तदर्थं वयं न स्वीकुर्मः. किमर्थं चेत् जन्मविषयक जन्मनि विषये तत्र जातः इति उपाधिकारसूत्रम् उच्यते. तत्र जातः इत्यर्थे प्रत्ययाः भवन्ति. इदानीं तत्र इति सप्तमी समर्थात् प्रातिपदिकात् ञाप् प्रातिपदिकात् भवः इत्यर्थे यथाविहितं प्रत्ययो भवति. उदाहरणं स्वीकुर्मः. सृघ्ने भवः. He exists in सृघ्न देश. सृघ्न शब्दात् अण् प्रत्ययः सृघ्नः. मथुरायां भवः. He resides in मथुरा नगरं. मथुरा शब्दात् अण् प्रत्ययः. यथा पूर्वम् आदिवृद्धिः यस्येति च इति अन्त्य अकारस्य वा इकारस्य वा लोपः भवति. माथुरः इति रूपं. राष्ट्रे भवः इत्यर्थे राष्ट्रशब्दात् घ प्रत्ययः. घ इत्यस्य इय इति आदेशः. राष्ट्र प्लस् इय राष्ट्रियः. अत्र सूत्रे तत्र इति शब्दः गृहीतः. किमर्थम् एतत् तत्र इति शब्दः गृहीतः? पूर्वं तत्र इति अनुवर्तते एव. पूर्वसूत्रेभ्यः अनुवर्तते एव. तथापि पुनः अत्र तत्र ग्रहणम्. इतः पूर्वसूत्रे तदस्य सोढम् इति सूत्रे तदस्य इति तद् अस्य इति अस्य इति अर्थः. तद्दिति प्रथमा समर्था विभक्ति. तद् तस्य निवृत्त्यर्थं पुनः तत्र ग्रहणं कृतम् अत्र.
आगामि अनन्तरसूत्रं दिगादिभ्यो यत् 54th तत्र भवः इति अनुवर्तते। दिगादिभ्यः दिक् आदिभ्यः दिक् मीन्स् डायरेक्शन इच्छादिभ्यः दिगादिगणः उच्यते तस्मिन् गणे ये वर्तन्ते तेभ्यः प्रातिपदिकेभ्यः यत् इति प्रत्ययो भवति तत्र भवः इत्यर्थे। अत्र अस्य अण् इत्यस्य छ इत्यस्य वा अपवादः। अण् इति प्राग्दीव्यतो अण् इति उत्सर्गप्रत्ययः तस्य अपवादत्वं भवति। अनन्तरम् अत्र दिगादिगणे केचन वृद्धसंज्ञकाः प्रातिपदिकानि वर्तन्ते। तर्हि तेषां छ इति वृद्धात् छः इति प्राप्तस्य छ प्रत्ययस्य अत्र अपवादत्वेन अत्र यत् इति प्रत्ययः स्वीकृतः। उदाहरणं दिश् दिक् शब्दः दिक् इत्यस्य दिश् इति प्रातिपदिकं दिशि भवम् दिशि भवम् इत्युक्ते in a particular direction it exists. दिश् तस्मात् यत् प्रत्ययः दिश्यम्। एवञ्च वर्गे भवम् वर्ग इति द्वितीय शब्दः तस्मिन् गणे वर्गे भवम् वर्गः इत्यस्मिन् भवति इत्यर्थे वर्गशब्दात् यत् प्रत्ययः वर्ग्यम्। दिगादिगणः दिश वर्ग पूग गण पक्ष धारया मित्र अंतर पथिन् रहस् अलीक उखा साक्षिन् आदि अंत मुख जघन मेध यूध। अनन्तरं गणसूत्रं वर्तते उदकात् संज्ञायाम् उदकशब्दात् एतः प्रत्ययः यत् भवति संज्ञायां गम्यमाने न्याय वंश अनुवंश विष काल अप् आकाशः। अत्र अस्मिन् गणे मुख जघन इति शब्दौ वर्तेते। एतद् मुख सामान्येन मुख जघन इति शरीरावयवौ। अत्र शरीरावयवस्य अर्थः न स्वीकरणीयः अशरीरावयव अर्थः एव स्वीकरणीयः। अशरीर विषये कः अर्थः भवति मुखशब्दस्य अग्रभागः इति भवति फ्रंट पोर्शन। जघनशब्दस्य अन्तिमभागः इति अर्थो भवति। तयोरर्थयोः मुख एंड जघन स्वीकरणीयौ। तर्हि सेनामुख शब्दस्य उदाहरणं स्वीकुर्मः। सेनामुख मीन्स् अग्र सेनायाः अग्रभागः। सेनामुख शब्दात् तत्र भवः इत्यर्थे यत् प्रत्ययः सेनामुख प्लस् य सेनामुख्यम् सेना जघन दट मीन्स सेनायाः अन्तिमभागः। तस्मात् शब्दात् यत् प्रत्ययः सेना जघन्यं तत्र भवः इत्यर्थे।
अनन्तरं केषाञ्चन अन्येषामपि शब्दानां प्रयोगं पश्यामः। गणशब्दः वर्तते। गणे गणे घणे गणे भवमित्यर्थे गण्यं गण प्लस् यत्। अन्तरशब्दः पठितः। अन्तरे भवति इत्यर्थे अंतर प्लस यत् अंतर्यम। रहसि रहस् शब्दः रहसि भवति। रहसि मीन्स सीक्रेटिवली। रहस् प्लस यत् प्रत्ययः रहस्यम। साक्षि शब्दात् साक्ष्यम। आदि शब्दात् आदि प्लस यत् आद्यम। अंत शब्दात् अंत्यम। मुख शब्दात् मुख्यम। जघन शब्दात् जघनीयम। मेध शब्दः पठितः तस्मात् यत् प्रत्ययः मेध्यम अशुद्ध पदार्थः इत्यर्थः। अनन्तरं यूध शब्दः यूध्यम। गणसूत्रं पठामः। उदकात् संज्ञायाम्। उदक शब्दात् यत् प्रत्ययो भवति संज्ञायां गम्यमाने संज्ञायां गम्यमानायां। संज्ञा मीन्स द प्रॉपर नाउन द नेम ऑफ समथिंग। सो हियर उदक शब्दात् यत् प्रत्ययः उदक प्लस य उदक्य भवति। साधारणतया स्त्रीलिङ्गे तस्य व्यवहारः उदक्या इति रूपम्। उदक्य रजस्वला स्त्री इत्यर्थः। A woman in her periods is called udakya. Then संज्ञायाम इति किम? असंज्ञायाम। उदक शब्दात् यत् प्रत्ययः न भवति उत्सर्ग प्रत्ययः अण्णेव भवति। उदक प्लस अण्ण औदकः उदके भवति इत्यर्थः। औदको मत्स्यः ए फिश existing in water. न्याय शब्दात् न्याय्यम। वंश शब्दात् वंश्यम। काल शब्दात् काल्यम इत्यादयः। Going to the next sutra 55. शरीरावयवाच्च तत्र भवः इति अनुवर्तते। यत्तपि शरीर अवयवाच्च। We have come across some sharira avayavas in the previous sutra, but we have not taken in that meaning. But here practically we are going to take sharira avayavas. Avayava means limbs. Sharira means body. Prani kaya. Shariram means prani kaya. The limbs of shariram are taken here. हस्ता पादा इत्यादि। तत्र भवः इत्यर्थे शरीरावयववाचिनः प्रातिपदिकात् यत् प्रत्ययो भवति अणु अपवादत्वेन। शरीरावयवः। There are so many limbs named differently. Danteshu bhavam. It exists in teeth. दंत शब्दात् यत् प्रत्ययः दन्त्यम। कर्णयोः भवम् एक्सिस्टिंग इन ईयर्स। कर्ण शब्दात् यत् कर्ण्यम। ओष्ठयोः भवम् ओष्ठ मीन्स लिप्स। ओष्ठयोः भवम् एक्सिस्टिंग इन द लिप्स। ओष्ठ शब्दात् यत् प्रत्ययः ओष्ठ्यम। पाद इत्यादि शब्दाः अपि वर्तन्ते शरीरावयवेषु। पादशब्दः वृद्धसंज्ञकः। वृद्धात् छः इति छः अन्वेति। किन्तु एतद् परं सूत्रमिति कृत्वा अत्र यत् प्रत्ययः एव भवति। छं बाधित्वा यत् प्रत्ययः एव भवति। पाद प्लस य पाद्यम।
पादे भवमिति पाद्यम, पादयोः भवमिति पाद्यम. नेक्स्ट सूत्रम 56. द्रुति कुक्षि कलसि वस्ति अस्ति अहेर ढैं. संधि कृता द्रुति कुक्षि कलसि वत्स्यस्त्यहेर ढैं इति. So here the several pradipadikas have been mentioned. Some of them are about Sharira Avayavas and some of them are not Sharira Avayavas. So the specific pradipadikas are given here. Let us understand the meanings of these pradipadikas. Druti means charma vikara, a bag made of leather to hold water, or it can be simply skin in the meaning of skin. Kuchi is again Sharira Avayavaha. Kuchi means udaram, stomach. Kalasi is not Sharira Avayava. Kalasi means a pitcher. Pitcher means a small pot. Vasti is again Sharira Avayava. Vasti means the lower belly. Asti is not Sharira Avayava. Asti means existent. Here Asti should not be taken as Tigantam. It should be taken as a Pratipadikam. It is Avyayam. There are some Avyayas which resemble Vibhaktis. So this is also Vibhakti Pratirupakam Avyayam, Pratipadikam, not Tigantaha. Ahi is not a Sharira Avayava. Ahi means serpent. So, etebhya dhrutyadi shabdebhya dhai prachayo bhavati tatra bhavaha ityarthe. Drutau bhavam. Druti shabdat dhai prachayah. Dhasya eya iti adeshaha. Ayaneya ईना ईय इय फडघछघादीनां प्रत्ययादीनां इति आदेश प्रत्ययस्य आदेश सूत्रम. So here dha means eya adesha. So dhruti shabdat eya. This is a dhai. So adi vruddhi karakam yakarah vartate atra. So द्रु इति दकार ऋत्वौ ऋत्वस्य वृद्धिः आर् भवति दार्त्यम् इति रूपं भवति. द्रुतौ भवम् इत्यर्थे दार्त्यम्. नेक्स्ट वर्ड इज कुक्षि. कुक्षौ भवम्, एक्सिस्टिंग इन द स्टमक. कुक्षि शब्दात् ढै प्रत्ययः एयादेशः आदि वृद्धि. कौक्षेयम. कलस्याम भवम. कलसी is nothing but a pitcher, a small pot. कलस्याम भवम इत्यर्थे कलसी शब्दात् ढै एय आदेशः आदि वृद्धि. कालशेयम इति रूपम. वस्तौ भवम. वस्ति अस्ति शब्दः. वस्ति मीन्स लोअर बेली. वस्तौ भवम वस्ति शब्दात् तत्र भवः इत्यर्थे ढै प्रत्ययः एय. वास्तेयम्. अस्तौ भवम. अस्ति should not be taken as tigantam. Asti means existent. अस्तौ भवम इत्यर्थे अस्ति शब्दात् ढै. आस्तेयम्. अहेर भवम. अहि शब्दात् तत्र इति सप्तमी. अहि
अहौ अहौ भवम् इति अर्थे अहि शब्दात् ढै प्रत्ययः आहेयम् अहौ किं भवति वाट् एक्सिस्ट्स् इन् सर्पेण्ट् पाय्सन् आहेयम् अजरं विषम् incurable visham exists in the ahi, that is called aheyam. Let us go to the next sutra, 57. ग्रीवाभ्यो अन्नच तत्र भवः इति अनुवृत्तिः. ग्रीवाभ्यः ग्रीवा शब्दः ग्रीवा means neck. Why this ग्रीवाभ्यः इति बहुवचनं स्वीकृतम् अत्र? This neck contains many dhamanis, many veins. तेषां बहुत्वात् बहुवचनं कृतं. ग्रीवा शब्दात् अण् प्रत्ययो भवति. च इति चकारात् पूर्वसूत्रात् ढै अपि अनुवर्तयितुं शक्यं भवति. सो ग्रीवा शब्दात् अण् प्रत्ययो भवति, ढै च भवति. तत्र भवः इत्येतस्मिन् विषये ग्रीवा शब्दः शरीरावयवः. शरीरावयवाच्य इति पूर्वसूत्रेण यत् प्राप्तः तस्य अपवादः अण्. केवल ग्रीवा शब्दादेव अण्. Then the udaharanam will be ग्रीवासु भवम् exists in the neck. ग्रीवा शब्दात् अण् प्रत्ययः. यस्येति च इति आकारस्य लोपः आदिवृद्धि ग्रैवम् इति रूपं भवति. अथवा ढै प्रत्यययोगेन ग्रीवा प्लस एय आदिवृद्धि ग्रैवेयम, ग्रैवम and ग्रैवेयम. It exists in the neck. So this can be applied, this can mean a necklace, an ornament betaking in the neck. Going to the next sutra, गंभीरान्यः तत्र भवः इति अनुवृत्तिः. गंभीरात् इति सन्धिविभागः. गंभीरशब्दात् गंभीरशब्दः we can take as a नामवाचकम् or a विशेषणम् also. गंभीरा as a नामवाचकम् it means padmam, lotus. गंभीरशब्दः विशेषणत्वेन डेप्थ, profound इत्यादि अर्थेषु भवति. Both we can take here. So गंभीर शब्दात् ञः प्रत्ययो भवति तत्र भवः इत्येतस्मिन् विषये. The प्रत्यय here is ञः. प्रथमं ञकारः अनन्तरं यकारः. ञकारत्वेन अत्र आदिवृद्धि भवति. य इति शिष्यते. अणो अपवादः. गंभीरे भवम् अत्र आदिवृद्धिर्भवति. गांभीर्यम् इति रूपं भवति. गांभीर्यं गंभीरस्य भावः. If you take it as विशेषणं, गांभीर्यं means a depth. If you take it as नामवाचकं, in the lotus, existing in the lotus इत्यर्थः. There are two vartikams under this rule. बहिर्देव पंचजनेभ्यश्च इति वक्तव्यम. So he has taken some more words here. Against those words also ஞः is to be added. What are the words? bahir. Bahir iti avyayam, outside ichartha. Deva. Deva is deity. Panchajana. Panchajana is the name of a particular Rakshasa
or generally for Rakshasas, Panchajana is the word applied. After these words, Tatra Bhavaha Icharthe Nyaha Prachayaha Vidhatum Shakyate. So, Bahir Bhavam, a thing existing in the outside. Bahis Shabdat Nyaha Prachayaha. Atra Bahishaha Tilopaha iti Sutrena etat sutram Pragdivyato Anaha An iti sutrasya vyakhyane etad Mahabhashya vakyam. So, Tilopah karniyaha. So, Bahis, there T is is. Is ityasya lopaha. Bah bhavati. Anantaram ya. Adi vruddhi. Bah plus ya. Bahyam. Existing outside. Deva shabdat. Deve bhavam. Icharthe. Deva plus nyaha. Daivyam. Panchajane bhavaha. Icharthe. Panchajana shabdat. Panchajanyam. Adi vruddhi ya. Panchajanyam. Panchajanyam is the name of the conch of Sri Krishna. Another Vartikam. Chaturmasad yajne vaktavyaha. Chaturmasa shabdaha yajne gamyamane tasmadapi nyaha prachayo bhavati tatra bhavaha icharthe. So, yajna means some vrata. Chaturmasa plus ya. Adi vruddhi. Chaturmasya iti rupam. Chaturmasyo yajnaha. Chaturmasyani vratani. There is another word, Chaturmasaha. Sanyasinaha. Chaturmasam te anubhavanti. That is quite bhinnam. Yajne gamyamane eva etad vartikam. Now going to the next sutra, 59. Avyayi bhavacha tatra bhavaha nyaha iti prachayah anuvartate. Avyayi bhavat cha. Avyayi bhava samasat icharthaha. Already we have studied Avyayi bhava samasaha very clearly in the samasa prakaranam. So, Avyayi bhava sanya yasmin yasya samasasya asti tad Avyayi bhava sanyakat pratipadikat nyaha prachayo bhavati tatra bhavaha icchetasmin vishaye. Ano apavadaha. Now, Avyayi bhava, it looks as though on any Avyayi bhava samasa this can be levied. But actually, sarvasmat Avyayi bhavat etad nabhavati. Parimukham iti ganaha uchyate. Tasmin gane vartante tebhyaha Avyayi bhavebhyaha eva etad prachayo bhavati. Ganapathe tasya nirdeshaha bhavati. We will take up Ganapatha a little later. Now the prayogas. Parimukham bhavam. Parimukham iti avyayam. So we don't add any vibhakti prachaya. Parimukham bhavam. That means parimukham means pari means sarvatra. Sarvato mukham icharthaha. Parimukham bhavam icharthe parimukha shabdat nyaha prachayah. Adi vruddhi parimukhyam iti rupam. Sarvato mukham icharthaha. Sarvato mukham bhavati icharthaha.
परिहनुभवम, परिहनु शब्दात् यहाँ प्रत्ययः पारिहनु भवति उकारान्तं ओर् गुणः इति उकारान्त प्रातिपदिकस्य तद्धिते परे गुणः भवति। सो उकारः ओकारः भवति पारिहनो भवति, पारिहनो प्लस् य अवादेशः पारिहनव्यम्। परिमुखादेः अन्यत्र अव्ययीभावात् एषः प्रत्ययः न भवति। फॉर एग्जाम्पल उपकूलम् इति अव्ययीभावसमासः, कूलस्य समीपम् इत्यर्थे अव्ययीभावसमासः, अव्ययं विभक्ति समीप समृद्धि इत्यादि सूत्रेण। उपकूल शब्दात् एतत् प्रत्ययं न भवति। उपकूले भवम् अन्येव भवति, औपकूलम्। परिमुखादिगणः पठ्यते, परिमुख, परिहनु, पयोष्ठ, पर्यूलु, पर्यूलू, औपमूल, खल, परिसीर, अनुसीर, उपसीर, उपस्थल, उपकलाप, अनुपथ, अनुखड्ग, अनुतिल, अनुशीत, अनुमाश, अनुयव, अनुयूप, अनुवंश इति एते समासाः अत्र गणे पठिताः। तेभ्यः समासेभ्यः एव एते सर्वे अपि अव्ययीभावसमासाः। एतेभ्यः समासेभ्यः समासप्रातिपदिकेभ्यः एव अन्यः प्रत्ययो भवति, तत्र भवः इत्यर्थे। 60 सूत्र नंबर 60 अंतः पूर्वपदात् थै अव्ययीभावात् इति अनुवर्तते, तत्र भवः इति प्रत्ययस्य अर्थः। व्हाट इज द प्रातिपदिकम लाइक? अंतः पूर्वपदात्। अंतः पूर्वपदम मीन्स अंतः पूर्वपदम यस्य। अंत शब्दः पूर्वपदं भवेत् अव्ययीभावसमासे, विभक्त्यर्थे सप्तम्यर्थे समस्यते, अव्ययीभावसमासो भवति। सो अंतःपूर्वपद अव्ययीभावसमासात् ठञ् प्रत्ययो भवति, तत्र भवः इत्यर्थे ठञ्। सो हियर अगेन अत्र पूर्वम् अव्ययीभावाच्च इति ञः प्रत्ययः उक्तः, तस्य ठञ् प्रत्ययः विहितः। This can be taken as the apavada, because this is also avyayibhava. You can take it as the ஞः apavadaha or anah apavadaha. Let us take some words with antah purvapadam. Purvapadam antah bhavati. Antah iti avyayam. So antarveshma iti antar shabdat purvapadatvat avyayibhava samasah. This means inside the house. Veshma means house. Antarveshma tatra bhavaha ityarthe ठञ् प्रत्ययः, ठस्य इकादेशः। अंतर्वेश्म प्लस इक आदिवृद्धि आंतर्वेश्म इक यस्येति च अकारस्य लोपः आंतर्वेश्मिकम् इति रूपम्। Another word meaning the same thing, antargeha. Geha also means house, inside the house. Antargeha shabdat ठञ् प्रत्ययः। आंतर्गेहिकम् अंत पुस्तकान्तरे इतोपि उदाहरणद्वयम् उदाहृतम्। आंतरगारिकम्, अगारः इट् आल्सो इट मीन्स हाउस। आंतर्मालिकम्, अंतर्मालिका शब्दात् ठञ् प्रत्ययः।
Antarmalikam. Now we have got a good number of Vartikams, short Vartikams. About 13 Vartikams are present here. We will take up one by one. Samana Shabdat Thai Vaktavyaha. So here Antah Purvapada iti Sutre Uktam Asit. Some more words the Vartikakara is adding to the list. Samana Shabdat. Samana iti Shabdaha. Samana means equal. Samane Bhavam icharthe. Samana Shabdat Thai. As usual, Adi Vruddhi and Ikadeshaha. Samanikam. Tad Adescha iti another Vartikam. Samana Shabdadehe icharthaha. Samana Shabdat Thai Prachayaha Uktaha. Samana Shabda Adi. That is words Pratipadikams having Samana as the Adi Padam, Purva Padam. Samana Shabdadescha Thai Vaktavyaha. Samana Grama Shabdat Thai. Samana Gramikam. As usual, Adi Vruddhi Ikadeshaha. Samana Desha Shabdaha. Samana Desha Shabdat Thai Tatra Bhavaha icharthe. Samana Deshikam. Another Vartikam. Adhyatmadibhyascha. Adhyatma Adibhyascha. Thai Vaktavyaha. Adhyatma. What do you mean by Adhyatma? Adhi is Adhikaranartha. Within the Atma. Adhyatma Shabdat Thai. Adi Vruddhi Ika Adeshaha. Adhyatmikam. Evancha Adhideva Shabdaha. Adhyatma, Adhideva, Adhibhautika Ichadi. Adhideva, existing in the Deva. Adhideva Shabdat Thai. Adhidaivikam. Adhibhautika Shabdaha. Etad Adhibhuta Shabdaha. This is Adhibhautikam. Atra Adhichasya Akarasya Vruddhihi Bhuta Shabdasyapi Vruddhihi Ubhayapada Vruddhihi Atra Anushatikadinam cha iti we are going to come across in 7th chapter. Tasmat Sutrat Ubhayapada Vruddhihi Adhishabdaha Bhuta Shabdaha Ubhayapadam Adhishabdadapi Vruddhihi Bhuta Shabdadapi Vruddhihi Adi Bhautikam Evancha Adhideva Shabdadapi Ubhayapada Vruddhihi. Another Vartikam. Urdhvandamacha Thai Vaktavyaha. Urdhvandama. Urdhvandama. Urdhva Shabdasya Samanarthaha eva Urdhvandama Shabdaha. Urdhvandama Shabdadapi Thai Vaktavyaha. Tatra Bhavaha icharthe. Urdhvandama plus Thai. Adi Vruddhi Ikadeshaha. Aurdhvam Damikaha. Another Vartikam. Urdhva Dehacha. Urdhva Deha Shabdadapi Thai Prachayo Bhavati Tatra Bhavaha icharthe. Urdhva Deha plus Thai. Aurdhva Dehikam iti Rupam. Another Vartikam. Lokottara Padacha iti. Lokottara. Uttara Padam in the Samasa should be Loka. Tasmadapi Thai Prachayo Bhavati Tatra Bhavaha icharthe. Ihaloka is the Udaharanam. Ihaloka Shabda. Ihaloka means the Loka existing here.
इहलोक शब्दात् ठञ्. Here also अनुशतिकादीनां च इति सूत्रेण उभयपदवृद्धिः. इह शब्दस्य आदिवृद्धिः देहशब्दस्यापि आदिवृद्धिः. सो और्ध्वदैहिकम् और्ध्वदेहिकं देयर अभयपदवृद्धि इज नॉट देयर. लोकोत्तरपदस्य वर्तते. इहलोक शब्दात् ठञ्. हियर यू गॉट उभयपदवृद्धि. इह ऐह भवति, लोक लौक भवति. ऐह लौकिकं परलोक शब्दात्. परलोक शब्दात् अत्रापि उभयपदवृद्धिः. पारलौकिकं. गोइंग टू द नेक्स्ट वार्तिकं. मुख पार्श्व शब्दाभ्यां तसंताभ्यां ईय प्रत्ययो वक्तव्यः. मुख पार्श्व शब्दाभ्यां तसंताभ्यां. That is mukha and parshva, they should be made tasantah. That means mukhatah parshvatah iti. Tebhya tabhyam shabdabhyam iya prachayo bhavati. Here avyayanam bhamatre tilopaha iti sutrah vartate. Sutram vartate. This is tasantam. Tasantam, it is vibhakti vibhaktyardhe bhavati. Panchamya sasil ichyardhe iti vibhaktyardhe. Mukhatas iti avyayam bhavati. Avyayanam bhamatre tilopaha. Atra tilopah kartavya before affixing the प्रत्यय. मुखतस प्लस इया. मुखतस मध्ये टी अस. सो मुखतस बिकम्स मुखत. मुखत प्लस इया मुखतीयम इति रूपं भवति. पार्श्वतस. पार्श्वत मुखतस मीन्स इन द फ्रंट. पार्श्वतस मीन्स in the sides. Parshvatas plus iya. Atrapi parshvatas is avyayamiti krutva tilopaha. Parshvat bhavati. Parshvat plus iya. Parshvatiyam. Another vartikam states janaparayoho kukcha. इत पूर्वमपि एतद् वार्तिकम् अस्माभिः पठितं. जनपरयोः कुक् च. जनशब्दाच्च परशब्दाच्च ईय प्रत्ययो भवति. तद् संनियोगेन कुक् इति आगमो भवति. सो व्हेन यू अप्लाई द आगम, कुक् मीन्स kakara. Janaka, it will become Janaka. Paraka. Janak, Parak. Janak plus Iya. Janakiyam. Parakiyam. Janakiyam means it exists in the people. Parakiyam means it exists in the others. Another Vartikam states Madhya Shabdad Iyaha वक्तव्यः. ईय प्रत्ययः मध्य शब्दात्. मध्य प्लस ईय यस्येति च मध्यीयः. Here only ईय is added, so no आदिवृद्धिकारक संज्ञा. मध्यीयः. Another Vartikam states मन मीयौ च प्रत्ययौ वक्तव्यौ. मध्य शब्दादेव. मध्य शब्दात् मण् प्रत्ययः. मण् नकारः इति भवति.
तस्य इत्वेन आदिवृद्धिरपि भवति. मध्य विल बिकम माध्य. मध्य प्लस मण् माध्यमं भवति. मध्य शब्दात् मीय प्रत्ययः. मध्य शब्दात् मीय प्रत्ययः. मीय इट डजंट कंटेन आदिवृद्धि कारक संज्ञा. सो मध्य प्लस मीय मध्यमीयम. अनदर वार्तिकम अबाउट मध्य शब्द ओनली. मध्यो मध्यम दिनंच अस्मात्. अत्र देयर आर टू स्टेटमेंट्स. मध्यो मध्यम. मध्य शब्दस्य मध्य भाव मध्यम भावः. सो आदेशः मध्य शब्दः शुड बी रिप्लेस्ड बाय मध्यम. तस्मात् दिनन् इति प्रत्ययः. दिनन् नकारः इत्. सो ओनली दिन सब्सिस्ट्स. सो मध्य शब्दस्य मध्यम इति आदेशः. तस्मात् दिन इति प्रत्ययः आदिवृद्धि. सो मध्ये भवम् इत्यर्थे मध्य शब्दस्य मध्यम भवार्धे दिनं प्रत्ययः माध्यन्दिनम् इति रूपं भवति. सूत्रम् अनन्तरवार्तिकं स्थाम्नः लुग्वक्तव्यः. स्थामन् शब्दात् स्थाम्नः इति स्थामन् शब्दस्य पंचमी अथवा षष्ठी. स्थामन् शब्दान्तात् इत्यर्थः. So we will take the word with ashva as a purvapadam and sthaman as uttarapadam. Sthama means balam. Sthama tasya asti iti bahuvrihi samase ashwadhama iti rupam. That has come from ashva plus sthama. एतद् पुरुषोदरादित्वात् सकारस्य तकारो भवति. सो अश्वस्थाम विल बिकम अश्वत्थाम. सकारस्य तकारः. ततो भव तत्र भवः इत्यर्थे स्थाम्नः अकारः. स्थाम्नः अकारः. सो अकार प्रत्ययस्य अनेन वार्तिकेन लुक् भवति. सो अश्वत्थामन् प्लस आ इत्यस्य लुक्. अश्वत्थामन् एव तिष्ठति. नकारान्त शब्दः प्रथमा एकवचनम् अश्वत्थामा इति भवति. अश्वत्थामा इज द सन ऑफ द्रोणाचार्य इन महाभारत. अनदर वार्तिकम सेज अजिनान्ताच्च इति. अजिनान्ताच्च लुक् इति अनुवृत्तिर्भवति. प्रत्ययस्य लुक् भवति अजिनान्त शब्दात्. अजिना मीन्स चर्म. अजिनान्त शब्दः वी कैन टेक वृकाजिन शब्दः. वृकस्य अजिन अजिनं यस्य. ए पर्सन हू वेयर्स ए सन्यासी हू वेयर्स द चर्म of vrika wolf. वृकजिन वृकाजिनः. वृका प्लस अजिना वृकाजिना. प्रत्ययस्य लुक् भवति वृकाजिनः. सिंहाजिनः. सिंहस्य अजिनं धरति इति सिंहाजिनः. अजिनः मीन्स चर्म. बहुव्रीहि समासः. So we have finished 13 vartikas here. Now let us go to the next sutra. ग्रामात् पर्यनुपूर्वात्. ठञ् इति अनुवर्तते तत्र भवः इति प्रत्ययस्य अर्थः. अव्ययीभावात् अपि अनुवर्तते. ग्रामात् ग्रामशब्दात्. पर्यनुपूर्वात् परि अनुपूर्वात्.
परिपूर्वक ग्राम शब्दात् अनुपूर्वक ग्राम शब्दात् परिग्राम अनुग्राम इति अव्ययं विभक्ति समीप समृद्धि वृद्ध्यर्थ इत्यादि सूत्रेण अव्ययी भाव समासः। अव्ययी भाव समासात् ठै प्रत्ययो भवति तत्र भवः। परि अनुपूर्वक ग्राम शब्दान्तात् ठै प्रत्ययो भवति। दिस इज आल्सो अणः अपवादः। परिग्राम शब्दात् ठै पारिग्रामिकः एज बिफोर आदिवृद्धि एंड ठस्य इकादेशः। अनुग्राम शब्दात् आदिवृद्धि इकादेशः आनुग्रामिकः। विल गो टू द नेक्स्ट सूत्र 62nd। जिह्वामूल अंगुलेः छः तत्र भवः इति अनुवृत्तिः। जिह्वामूल शब्दः अंगुलि शब्दः ताभ्यां छः प्रत्ययो भवति तत्र भवः इत्यर्थे। जिह्वामूल मीन्स द बेस ऑफ द टंग, it exists in the kantha. Anguli means finger. So जिह्वामूल शब्दात् अंगुलि शब्दाच्च छः प्रत्ययो भवति तत्र भवः इति एतस्मिन् विषये। शरीरावयवाच्च इति जिह्वामूल एंड अंगुलि देयर आर शरीरावयवास्। शरीरावयवाच्च इति अत्र यत् प्राप्तः तस्य अपवादत्वेन छः। जिह्वामूल शब्दात् छ छस्य ई आदेशः जिह्वामूलीयम्। अंगुली शब्दात् छः अंगुलीयम्। विथ दिस लेट अस कम टू अवर रिफ्रेन। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यंकरवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति।